अभिवादये। अयमहमस्मि तेजः प्रकाशः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य कुर्यात् देशत्रयस्य यात्रायै प्रस्थानम्। राष्ट्रपतेः प्रबोवो सुबियांतो इत्येतस्य निमन्त्रणे जुलै मासस्य 6 दिनाङ्कतः 8 दिनाङ्कं यावत् इंडोनेशिया देशस्य यात्रायां भवेत् प्रधानमन्त्री मोदी। ततः ऑस्ट्रेलिया न्यूजीलैंड देशद्वयोः अपि यात्रां कुर्यात्। सहकारिता मन्त्रालयस्य अद्य अस्ति 5मः स्थापना दिवसः। सहकारी क्षेत्रेण सम्बद्धैः जनैः साधयेत् संवादं। गृह सहकारिता मन्त्री अमित शाह नवदेहल्यां भवेत् तत् आयोजनम्। श्रीराम जन्मभूमि तीर्थक्षेत्र न्यासस्य सदस्यानां समुपवेशनमद्य। कथितस्य श्रद्धाभावेन समर्पितस्य अपहरणसम्बद्धस्य विवादस्य निष्पक्ष निरीक्षणे भवेद् विशिष्य तत्र चर्चा। श्रीराममन्दिर जन्मभूमि तीर्थक्षेत्रस्य अध्यक्षः महन्त नृत्यगोपालदासः करिष्यति एतदध्यक्षताम्। समस्ते अपि देशे मानसून अर्थात् प्रावृट्कालः सक्रियः सञ्जातः वर्तते। अनेक राज्येषु महद्वर्षाभ्यः वर्तते सञ्चेतना। महाराष्ट्र, गुजरात, सौराष्ट्र, छत्तीसगढ़ानि समेत्य अनेक राज्येषु महद्वर्षाभ्योऽपि सञ्चेतना प्रकाशिता वर्तते। देहल्याम् एतत् समीपवर्ति क्षेत्रेषु अपि स्युः मन्दतः तीव्राः वर्षाः। फीफा विश्व चषक प्रतियोगितायां हालांड इत्येतस्य उत्तमप्रदर्शनेन ध्वस्तः ब्राजील दलस्य स्वप्नः। नॉर्वे दलेन विहितः प्रतियोगितातः बहिः 2-1 गोलकाङ्कान्तरालेन रोमाञ्चकारी जयेन प्रथमवारम् उपान्त्यचक्रे प्राप्तं नॉर्वे दलम्। अथ वार्ताः सविस्तरम्। तत्र प्रधानमन्त्री मोदी अद्य प्रभृति अर्थात् जुलै मासस्य 6 दिनाङ्कतः 11 दिनाङ्कं यावत् त्रयाणां देशानां इंडोनेशिया, ऑस्ट्रेलिया, न्यूजीलैंड इत्येतेषां देशानां यात्रायै प्रस्थानं कुर्यात्। तावदसौ इंडोनेशिया गणराज्यस्य राष्ट्रपतेः प्रबोवो सुबियांतो इत्येतस्य निमन्त्रणे 6 दिनाङ्कतः 8 दिनाङ्कं यावत् इंडोनेशिया यात्रायां भविष्यति। इयं हि प्रधानमन्त्रिणः इंडोनेशिया गणराज्यस्य चतुर्थी यात्रा वर्तते। अवधेयमस्ति यत् 18अधिक-2000 मे मासि भारत इंडोनेशिया सम्बन्धाः व्यापक रणनीतिक सहभागितास्तरं यावत् उन्नतस्तरं प्रापिताः आसन्। ततः परम् इयं प्रधानमन्त्री मोदिनः प्रथमा यात्रा भविष्यति। ततः 8 दिनाङ्कात् 10 दिनाङ्कं यावत् ऑस्ट्रेलिया देशस्य प्रधानमन्त्रिणः एन्थोनी एल्बानीज़ इत्येतस्य निमन्त्रणे मेलबर्न इत्यत्र यात्रायां उभयोः प्रधानमन्त्रिणोः द्विपक्षीयवार्ताः स्युः। ततः 10 दिनाङ्कतः 11 दिनाङ्कं यावत् न्यूजीलैंड देशस्य प्रधानमन्त्रिणः क्रिस्टोफर लक्सन इत्येतस्य निमन्त्रणे ऑकलैंड यात्रायां भविष्यति। अवधेयमस्ति यत् 40 वर्षेषु न्यूजीलैंड देशस्य कस्यापि भारतीय प्रधानमन्त्रिणः इयं प्रथमा यात्रा वर्तते। अस्मत्सु केन न श्रुतं वाक्यम् एकस्मिन् देशे एकं चिह्नम्, एकं विधानम्, एकः प्रधानश्च। एतस्य संकल्पवचः पूरणाय प्रमुखतः यः स्मर्यति तस्यैव कोलकाता नगर्यां जातस्य जनसङ्घस्य संस्थापकस्य अध्यक्षस्य च तावत् अद्य अस्ति डॉक्टर श्यामा प्रसाद मुखर्जी वर्यस्य 25-100तमी जन्मजयन्ती। असौ प्रखरः राष्ट्रवादी, शिक्षावेद, कुशलः संघटनकर्ता, बह्वायामी व्यक्तित्वनिष्ठः च आसीत्। असौ न केवलम् अनुभवी राजनीतिज्ञः अपितु यथार्थत्वेन देशभक्तः आसीत्। डॉक्टर मुखर्जी वर्यः स्वकं समस्तं जीवनं देशस्य एकतायै, अखण्डतायै, देशवासिभ्यः कल्याणाय च समर्पितवान्। समस्तमपि राष्ट्रं तं नौति। एतत्क्रमे भारतीय जनता पार्टी इत्येतेन दलेन जून मासस्य 23 दिनाङ्कतः जुलै मासस्य 6 दिनाङ्कं यावत् आयोज्यते डॉक्टर श्यामा प्रसाद मुखर्जी स्मृति पक्ष विशेषः।
यस्यान्तर्गतं देहल्यां स्मृतिसङ्गोष्ठी समायोजिता अभवत्। नवदेहली जनपदे आयोजितां स्मृतिसङ्गोष्ठीं भाजपादलस्य राष्ट्रीयः प्रवक्ता राज्यसभा सांसदः डॉक्टर सुधांशु त्रिवेदी सांसदः पदासीना बांसुरी स्वराजश्च सम्बोधितवन्तौ। एतदवसरे डॉक्टर सुधांशु त्रिवेदी उक्तवान् यद् राष्ट्रवादः डॉक्टर श्यामा प्रसाद मुखर्जी वर्यस्य जीवनस्य मूलमन्त्रः आसीत्। आज हमारे जनसंघ के संस्थापक अध्यक्ष रहे डॉक्टर श्यामा प्रसाद मुखर्जी जी की 125वीं जयंती है और उन्होंने वो स्वतंत्र भारत के पहले बलिदानी थे जिन्होंने भारत की एकता और अखंडता के लिए अपने प्राणों की आहुति दी और उन्हीं के बलिदान की बदौलत यह स्थिति आई कि कश्मीर में प्रधानमंत्री का पद समाप्त हुआ, सर्वोच्च न्यायालय का अधिकार और चुनाव आयोग का अधिकार लागू हुआ और फिर उन्हीं के विचारों से प्रेरणा लेते हुए प्रधानमंत्री श्री नरेंद्र मोदी जी ने 2019 में धारा 370 को समाप्त करके कश्मीर का पूर्ण एकीकरण कराया। स्वामी विवेकानंद ने 1902 में अपने प्राण छोड़े थे और उससे पहले वो 1901 में अमरनाथ की गुफा की यात्रा करने के बाद उन्होंने भविष्यवाणी की थी एक शताब्दी के बाद भारत का गौरवशाली समय आ रहा है और यही वो समय था जब श्यामा प्रसाद मुखर्जी जी का जन्म हुआ था। एतत्क्रमे कोलकाता नगरे अपि अद्य भारत केसरी इत्युपाधिभूषितस्य डॉक्टर श्यामा प्रसाद मुखर्जी वर्यस्य 85+100तमे जयन्त्यवसरे स्मारकपरः कार्यक्रमः आयोजितः स्यात्। एतद्ध्यायोजनं संस्कृतिमन्त्रालयस्य अथ पश्चिमबंगाल प्रशासनस्य सहयोगेन जायते। कार्यक्रमे एतस्मिन् केन्द्रीय गृहमन्त्री अमित शाहः मुख्यातिथित्वेन सम्मिलितः भवेत्। तेन साकं केन्द्रीय संस्कृति पर्यटन मन्त्रिणं गजेन्द्र सिंह शेखावतं समेत्य नैके गणमान्यजनाः अपि उपस्थिताः भवेयुः। कार्यक्रमावधौ सामूहिकपरस्य वन्दे मातरम् इत्येतस्य गायनं तदनु सांस्कृतिकमन्त्रालयस्य CCRT इत्येतेन सुर संस्कृति एवं राष्ट्रम् इत्येतस्य गीतस्यापि प्रस्तुतिर्भवेत्। तावत् एतस्य संगीतमय कार्यक्रमस्य निदेशनपरं कार्यं पद्मश्री भूषित तरुण भट्टाचार्यः कृतवान् इत्यस्ति अवधानयोग्यः। एतेन सममेव डॉक्टर श्यामा प्रसाद मुखर्जी वर्यस्य जीवनाधृतं लघुचलचित्रम् अपि तस्य प्रतिमायां प्रदर्शितं भवेत्। सहकारिता मन्त्रालयस्य 5मः स्थापना दिवसः अद्य अस्ति। एतस्मिन् अवसरे केन्द्रीय गृह सहकारिता मन्त्री अमित शाह सहकारिता क्षेत्रे सम्बद्धैः जनैः संवादं साधयेत्। असौ नवदेहल्यां महत्वपूर्ण पदक्षेपाणां शिलान्यासनम् अथ उद्घाटनं चापि कुर्यात्। भाजपा इत्येतत् दलस्य राष्ट्रीयाध्यक्षः नितिन नवीनस्य अध्यक्षतायां लखनऊ नगरे NDA इत्येतस्य संयुतेः सहयोगिदलानां महत्वपूर्णम् उपवेशनं ह्यः समानुष्ठितं गतम्। एतस्मिन् उपवेशने आगामिनी रणनीतिपरे संघटनात्मक समन्वये विचारविमर्शः समभवत्। संजाते उपवेशने हि एतस्मिन् NDA इत्येतस्याः संयुतेः नैके प्रमुखाः नेतारः सम्मिलिताः अभवन्। उपवेशनात् परं भाजपा इत्येतस्य राष्ट्रीयाध्यक्षः नितिन नवीनः अभिव्यक्तवान् यत् उत्तरप्रदेशम् उत्तमप्रदेशं निर्मातुं NDA इत्येतस्याः सर्वैः सहयोगिदलैः कार्यं कृतम् अस्ति। अनुक्रमं तावद् उत्तरप्रदेशस्य उपमुख्यमन्त्री केशव प्रसाद मौर्यः समाजवादी पार्टी इत्येतत् दलम् आक्षिप्तवान् यद् उत्तरप्रदेशः सुशासनम् इच्छति। केन्द्रीय ग्रामीण विकास कृषि मंत्री शिवराज सिंह चौहानः दृश्य श्रव्य परान्तर्जालीय माध्यमेन समस्तैः राज्यैः समं संवादं साधितवान्। अथ विकसित भारत जी रामजी योजनायाः अन्तर्गतं प्रथमं देयराशिम् अपि प्रदत्तवान्। तावदेतस्मिन् अवसरे केन्द्रीय मंत्री अग्रे अकथयत् यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः संकल्प विकसित भारतस्य निर्माणस्य अस्ति अयं कालः। श्रीराम मंदिर संबद्धे अपहरण संबद्धे श्रद्धाभावेन समर्पितस्य अपहरण संबद्ध विवादे अनतिचिरम् एव अयोध्यायां सत्पुरुषाणां नाम साधूनां मण्डलोपवेशनम् अभवत्। उपवेशने हि एतस्मिन् सत्पुरुषाय चम्पतराय इत्येतस्मै पूर्णतः दोषमुक्तपरं प्रमाणपत्रं प्रदत्तं गतम्। चम्पतरायस्य समर्थने समागतेन साधुमण्डलेन कथितं यत् सर्वेषां साधूनाम् इच्छा अस्ति यत् सम्बद्धम् अनुदानयुतं मण्डलं
चम्पतरायस्य त्यागपत्रं नैव स्वीकरणीयम्। साधवः इतोपि कथितवन्तः यद् मन्दिरम् आलक्ष्य जनसञ्चारपटले विपरीतप्रलापाः जायमानाः सन्ति। अथ चम्पतरायस्य निष्ठायां पूर्णविश्वासः अपि वर्तते। ये आरोपाः चम्पतराये ख्यापयन्तः सन्ति ते सर्वेपि आरोपाः निराधारः सन्ति। SIT इत्येतस्य निरीक्षणात् परं न्यायस्य विजयः एव भवेत् इत्येव अवधेयम्। अत्रान्तरे श्रीराममन्दिरदानसम्बद्धं चौरकार्यप्रकरणम् अधुना निर्णायकचरणं स्पृशति। SIT इत्येतस्य दलस्य निरीक्षणकार्ये मन्दिरप्रबन्धनस्य वित्तगते आदानप्रदाने नैकेषां दोषाणां सङ्केतं मिलति। अस्य घटनाक्रमस्य मध्ये अद्य श्रीरामजन्मभूमितीर्थक्षेत्र ट्रस्ट इत्येतस्य न्यासस्य महत्त्वपूर्णोपवेशनं भवेत्, यस्मिन् महत्त्वपूर्णं निर्णयं स्वीकर्तुं शक्यते। उपवेशनस्य अध्यक्षता न्यासाध्यक्षः महन्तः नृत्यगोपालदासः वर्यः कुर्यात्। श्री राम जन्म तीर्थ क्षेत्र न्यास की बैठक 3 बजे मंदिर परिसर में संपन्न होगी। सभी 14 ट्रस्टी जो आज हैं सभी को सूचना गई है, सभी को निमंत्रण गई है। हम उम्मीद करते हैं कि सभी ट्रस्टी भाग लें। तो गोविंद देवगिरी जी ने सभी को सूचना भेजी है। हमारा विश्वास है कि सभी लोग भाग लेंगे। मध्यप्रदेशे नर्मदापुरम इत्येतस्य क्षेत्रस्य 22,200 दुर्वृत्ते मॉब लिंचिंग इत्येतस्य नाम जनसम्मर्द विहित हत्या प्रकरणे 14 संख्याकेभ्यः दोषिभ्यः आजीवन कारावासदण्डं प्रख्यापितवत्यै अतिरिक्त जनपद सत्र न्यायाधीश पदासीनायै तबस्सुम खान इत्येतस्यै कथितः भृशं तर्जनादिविषयः प्रकाशम् आयातः। एतस्मिन् विषये तावत् मध्यप्रदेशोच्च न्यायालयेन स्वतः संज्ञानं विधाय तस्याः सुरक्षायाः विशेषनिर्देशाः ख्यापिताः सन्ति। अवधेयमस्ति यद् एतत् प्रकरणजातम् उद्दिश्य अग्रिमवादश्रवणं तावत् एतस्य मासस्य 9 दिनाङ्के जायेत इति। अथ समस्ते देशे मानसून अर्थात् प्रावृट्कालः सक्रियः जायत। अनेक राज्येषु महद् वर्षाभ्यः सञ्चेतनाः प्रकाश्यमानाः सन्ति। महाराष्ट्र, गुजरात, सौराष्ट्र, छत्तीसगढ़ानि समेत्य अनेक राज्येषु महद् वर्षाभ्यः सञ्चेतनाः पुनः पुनः प्रकाशिता अस्ति। देहल्याम् एतत् समीपवर्ति क्षेत्रेषु अथ मन्दतः तीव्रतराः वर्षाः अपि सम्भवन्ति। फीफा विश्वचषक प्रतियोगितायां हालान्द इत्येतस्य उत्तमप्रदर्शनेन ध्वस्तः ब्राजील दलस्य स्वप्नः नॉर्वे दलेन प्रतियोगितातः बहिष्कृतः। 2-1 गोलकाङ्कान्तरालेन रोमाञ्चकारी जयेन उपान्त्यचक्रे नॉर्वे दलं प्रथमवारं प्राप्तम्। एतद्वार्ता संस्करणम् इदानीं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनः उपस्थास्यामः। तावत् शुभं मङ्गलं भूयात्।